सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। नवमः श्लोकः। दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधाः सलीलम्। पदच्छेदः। दृष्ट्वा अथ दैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिः विभो त्वम् आपातुकान् अविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधाम् अदधाः सलीलम्। अन्वयः। हे विभो, अथ कूटकिटिः त्वं दैत्यहतकेन रसातलान्ते संवेशितां वसुधां दृष्ट्वा आपातुकान् सुरारिखेटान् अविगणय्य झटिति सलीलं दंष्ट्राङ्कुरेण अदधाः। अथ श्रीवराहमूर्तेः भगवतः पृथिव्युद्धारणम् आह। हे विभो, हे विशेषेण भवनशील, अत्र किटिरूपं गृहीतवान्। अतः अनेन सम्बोधनेन कूटकिटिसम्पत्तिसाङ्गत्यं द्योत्यते। विभुः इत्यस्य शक्तिसम्पन्न इत्यर्थश्चेत् सर्वशक्तस्य विभोः भूम्युद्धरणं न आश्चर्याय लीला एव इति द्योत्यते। अथ वसुमती गवेषणानन्तरं जलाशये भूमेः अन्वेषणानन्तरं मायावराहः वराहवपुः त्वं भगवान् विष्णुः दैत्यहतकेन रसातलान्ते संवेशितां वसुधां दृष्ट्वा दैत्यहतकेन दैत्यः हतकः तेन दितेः पुत्राः दैत्याः ते असुराः हतकः नीचः दैत्यहतकेन असुराधमेन दुष्टदैत्येन केन हिरण्याक्षेण दैत्यहतकेन रसातलान्ते संवेशितां रसातलमध्ये विन्यस्तां वसुधां स्वप्रेयसीं भूमिं वसूनि रत्नानि दधाति धारयतीति वसुधा। वसुमती इति नाम भूमेः ज्ञातम्। अत्र वसुधा वसुधां दृष्ट्वा अवलोक्य वसुमतीं दृष्ट्वा आपातुकान् सुरारिखेटान् अविगणय्य पतनशीलः पातुकः आपातुकान् वराहमूर्तेः गवेषणं दृष्ट्वा युद्धार्थम् अभिमुखं धावतः प्रतिरोद्धुम् आगच्छतः सुरारिखेटान् सुराणाम् अरयः शत्रवः असुराः ते खेटाश्च तान् सुरारीन् खेटान् खेटः अधमः निकृष्टः असुराधमान् अविगणय्य अवज्ञाय तृणीकृत्य अगणयित्वा त्वं झटिति सलीलं दंष्ट्राङ्कुरेण वसुधाम् अदधाः। झटिति विना कालविलम्बं सलीलं लीला क्रीडा केलिः लीलया सह वर्तते इति सलीलं सलीलं यथा भवति तथा विलासेन सलीलम् इति धारणक्रियाविशेषणम्। कथम् अदधाः सलीलम् अदधाः। त्वं सलीलं दंष्ट्राङ्कुरेण दंष्ट्रा दन्तविशेषः दशनाग्रेण दंष्ट्राः एव अङ्कुराः तेन अङ्कुरः प्ररोहः दंष्ट्राङ्कुरेण वसुधाम् अदधाः उद्धृतवानसि। डुधान्य धारणपोषणयोः इत्यस्मात् लङि परस्मैपदे मध्यमपुरुषैकवचनम्। त्वं वसुधाम् अदधाः। अथ मायावराहः भगवान् विष्णुः वसुमती गवेषणानन्तरं दुष्टदैत्येन हिरण्याक्षेण रसातले विन्यस्तां स्वप्रेयसीं वसुधां दृष्ट्वा अभिमुखं धावतो
दुष्टासुरान् विना कालविलम्बं सलीलं दंष्ट्राङ्कुरेण उद्धृतवान्। दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकान् अभिगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधाः सलीलम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।